श्रीरविस्तोत्रम्। त्वं देवर्षिकर्ता च प्रकृतिः पुरुषः प्रभुः। छाया संज्ञा प्रतिष्ठापि निरालम्बो निराश्रयः। आश्रयः सर्वभूतानां नमस्तेस्तु सदा मम। त्वं देव सर्वतश्चक्षुः सर्वतः सर्वदा गतिः। सर्वदः सर्वदा सर्वः सर्वसेव्यस्त्वमार्तिः। त्वं देव ध्यानिनां ध्यानं योगिनां योग उत्तमः। त्वं भासा फलदः सर्वः सद्यः पापहरो विभुः। सर्वातिनाशमनो नासि करणं करुणा विभुः। दयाशक्तिः क्षमावाशः सघृणघृणमूर्तिमान्। त्वं देव सृष्टिसंहार स्थितिरूपः सुराधिपः। बकः शोषो वको दाहस्तुषारो दहनात्मकः। प्रणयतार्तिर्हरो योगी योगमूर्ते नमोऽस्तु ते। त्वं देव हृदयानन्द शिरो रत्नप्रभामणिः। बोधकः पाठकोऽध्यायी घ्राणो घ्राणात्मकः। त्वं देव नियमो न्यायी न्यायको न्यायवर्धनः। अनित्यो नियतो नित्यो न्यायमूर्ते नमोऽस्तु ते। त्वं देव त्रायसे प्राप्तान् पालयस्यर्पवस्थितान्। उद्रत्राणादितान् लोकान् लोकचक्षुर्नमोऽस्तु ते। दमनोऽसि त्वं दुर्दान्तः सध्यानां चैव साधकः। बन्धुः स्वबन्धुहीनानां नमस्ते बन्धुरूपिणे। त्वं देव ऋषिकर्ता च प्रकृतिः पुरुषः प्रभुः। छाया संज्ञा प्रतिष्ठापि निरालम्बो निराश्रयः। आश्रयः सर्वभूतानां नमस्तेस्तु सदा मम। त्वं देव सर्वतश्चक्षुः सर्वतः सर्वदा गतिः। सर्वदः सर्वदा सर्वः सर्वसेव्यस्त्वमार्तिः। त्वं देव ध्यानिनां ध्यानं योगिनां योग उत्तमः। त्वं भासा फलदः सर्वः सद्यः पापहरो विभुः। सर्वातिनाशमनो नासि करणं करुणा विभुः। दयाशक्तिः क्षमावाशः सघृणघृणमूर्तिमान्। त्वं देव सृष्टिसंहार स्थितिरूपः सुराधिपः। बकः शोषो वको दाहस्तुषारो दहनात्मकः। प्रणयतार्तिर्हरो योगी योगमूर्ते नमोऽस्तु ते। त्वं देव हृदयानन्द शिरो रत्नप्रभामणिः। बोधकः पाठकोऽध्यायी घ्राणो घ्राणात्मकः। त्वं देव नियमो न्यायी न्यायको न्यायवर्धनः। अनित्यो नियतो नित्यो न्यायमूर्ते नमोऽस्तु ते। त्वं देव त्रायसे प्राप्तान् पालयस्यर्पवस्थितान्। उद्रत्राणादितान् लोकान् लोकचक्षुर्नमोऽस्तु ते। दमनोऽसि त्वं दुर्दान्तः सध्यानां चैव साधकः। बन्धुः स्वबन्धुहीनानां नमस्ते बन्धुरूपिणे। त्वं देव ऋषिकर्ता च प्रकृतिः पुरुषः प्रभुः। छाया संज्ञा प्रतिष्ठापि निरालम्बो निराश्रयः। आश्रयः सर्वभूतानां नमस्तेस्तु सदा मम। त्वं देव सर्वतश्चक्षुः सर्वतः सर्वदा गतिः। सर्वदः सर्वदा सर्वः सर्वसेव्यस्त्वमार्तिः। त्वं देव ध्यानिनां ध्यानं योगिनां योग उत्तमः। त्वं भासा फलदः सर्वः सद्यः पापहरो विभुः। सर्वातिनाशमनो नासि करणं करुणा विभुः। दयाशक्तिः क्षमावाशः सघृणघृणमूर्तिमान्। त्वं देव सृष्टिसंहार स्थितिरूपः सुराधिपः। बकः शोषो वको दाहस्तुषारो दहनात्मकः। प्रणयतार्तिर्हरो योगी योगमूर्ते नमोऽस्तु ते। त्वं देव हृदयानन्द शिरो रत्नप्रभामणिः। बोधकः पाठकोऽध्यायी घ्राणो घ्राणात्मकः। त्वं देव नियमो न्यायी न्यायको न्यायवर्धनः। अनित्यो नियतो नित्यो न्यायमूर्ते नमोऽस्तु ते। त्वं देव त्रायसे प्राप्तान् पालयस्यर्पवस्थितान्। उद्रत्राणादितान् लोकान्। लोकचक्षुर्नमोऽस्तु ते। दमनोऽसि त्वं दुर्दान्तः सध्यानां चैव साधकः। बन्धुः स्वबन्धुहीनानां नमस्ते बन्धुरूपिणे। त्वं देवर्षिकर्ता च प्रकृतिः पुरुषः प्रभुः। छाया संज्ञा प्रतिष्ठापि निरालम्बो निराश्रयः। आश्रयः सर्वभूतानां नमस्तेस्तु सदा मम। त्वं देव सर्वतश्चक्षुः सर्वतः सर्वदा गतिः। सर्वदः सर्वदा सर्वः सर्वसेव्यस्त्वमार्तिः। त्वं देव ध्यानिनां ध्यानं योगिनां योग उत्तमः। त्वं भासा फलदः सर्वः सद्यः पापहरो विभुः। सर्वातिनाशं नो नासि करणं करुणा विभुः। दया शक्तिः क्षमावाशः सघृणघृणमूर्तिमान्। त्वं देव सृष्टिसंहार स्थितिरूपः सुराधिपः। बकः शोषो वको दाहस्तुषारो दहनात्मकः। प्रणयतार्तिर्हरो योगी योगमूर्ते नमोऽस्तु ते। त्वं देव हृदयानन्द शिरो रत्नप्रभामणिः। बोधकः पाठकोऽध्यायी घ्राणो घृणात्मकः। त्वं देव नियमो न्यायी न्यायको न्यायवर्धनः। अनित्यो नियतो नित्यो न्यायमूर्ते नमोऽस्तु ते। त्वं देव त्रायसे प्राप्तान् पालयस्यर्पवस्थितान्। उद्धृत्राणादितान् लोकान् लोकचक्षुर्नमोऽस्तु ते। दमनोऽसि त्वं दुर्दान्तः सध्यानां चैव साधकः। बन्धुः स्वबन्धुहीनानां नमस्ते बन्धुरूपिणे। त्वं देव ऋषिकर्ता च प्रकृतिः पुरुषः प्रभुः। छाया संज्ञा प्रतिष्ठापि निरालम्बो निराश्रयः। आश्रयः सर्वभूतानां नमस्तेस्तु सदा मम। त्वं देव सर्वतश्चक्षुः सर्वतः सर्वदा गतिः। सर्वदः सर्वदा सर्वः सर्वसेव्यस्त्वमार्तिः। त्वं देव ध्यानिनां ध्यानं योगिनां योग उत्तमः। त्वं भासा फलदः सर्वः सद्यः पापहरो विभुः। सर्वातिनाशं नो नासि करणं करुणा विभुः। दया शक्तिः क्षमावाशः सघृणघृणमूर्तिमान्। त्वं देव सृष्टिसंहार स्थितिरूपः सुराधिपः। बकः शोषो वको दाहस्तुषारो दहनात्मकः। प्रणयतार्तिर्हरो योगी योगमूर्ते नमोऽस्तु ते। त्वं देव हृदयानन्द शिरो रत्नप्रभामणिः। बोधकः पाठकोऽध्यायी घ्राणो घृणात्मकः। त्वं देव नियमो न्यायी न्यायको न्यायवर्धनः। अनित्यो नियतो नित्यो न्यायमूर्ते नमोऽस्तु ते। त्वं देव त्रायसे प्राप्तान् पालयस्यर्पवस्थितान्। उद्धृत्राणादितान् लोकान् लोकचक्षुर्नमोऽस्तु ते। दमनोऽसि त्वं दुर्दान्तः सध्यानां चैव साधकः। बन्धुः स्वबन्धुहीनानां नमस्ते बन्धुरूपिणे। त्वं देव ऋषिकर्ता च प्रकृतिः पुरुषः प्रभुः। छाया संज्ञा प्रतिष्ठापि निरालम्बो निराश्रयः। आश्रयः सर्वभूतानां नमस्तेस्तु सदा मम। त्वं देव सर्वतश्चक्षुः सर्वतः सर्वदा गतिः। सर्वदः सर्वदा सर्वः सर्वसेव्यस्त्वमार्तिः। त्वं देव ध्यानिनां ध्यानं योगिनां योग उत्तमः। त्वं भासा फलदः सर्वः सद्यः पापहरो विभुः। सर्वातिनाशं नो नासि करणं करुणा विभुः। दया शक्तिः क्षमावाशः सघृणघृणमूर्तिमान्। त्वं देव सृष्टिसंहार स्थितिरूपः सुराधिपः। बकः शोषो वको दाहस्तुषारो दहनात्मकः। प्रणयतार्तिर्हरो योगी योगमूर्ते नमोऽस्तु ते। त्वं देव हृदयानन्द शिरो रत्नप्रभामणिः। बोधकः पाठकोऽध्यायी घ्राणो घृणात्मकः। त्वं देव नियमो न्यायी न्यायको न्यायवर्धनः। अनित्यो नियतो नित्यो न्यायमूर्ते नमोऽस्तु ते। त्वं देवत्रायशे प्राप्तान् पालयस्यर्पवस्थितान् उद्धृत्राणादितान् लोकान् लोकचक्षुर्नमोऽस्तु ते। दमनोऽसि त्वं दुर्दान्तः सध्यानां चैव साधकः बन्धुः स्वबन्धुहीनानां नमस्ते बन्धुरूपिणे। त्वं देवर्षिकर्ता च प्रकृतिः पुरुषः प्रभुः छाया संज्ञा प्रतिष्ठापि निरालम्बो निराश्रयः आश्रयः सर्वभूतानां नमस्तेस्तु सदा मम। त्वं देव सर्वतश्चक्षुः सर्वतः सर्वदा गतिः सर्वदः सर्वदा सर्वः सर्वसेव्यस्त्वमार्तिः। त्वं देव ध्यानिनां ध्यानं योगिनां योग उत्तमः। त्वं भासा फलदः सर्वः सद्यः पापहरो विभुः सर्वातिनाशमनो नासि करणं करुणा विभुः। दया शक्तिः क्षमावाशः सघृणघृणमूर्तिमान् त्वं देव सृष्टिसंहार स्थितिरूपः सुराधिपः। बकः शोषो वको दाहस्तुषारो दहनात्मकः प्रणयतार्तिर्हरो योगी योगमूर्ते नमोऽस्तु ते। त्वं देव हृदयानन्द शिरो रत्नप्रभामणिः बोधकः पाठकोऽध्यायी घ्राणो घ्राणात्मकः। त्वं देव नियमो न्यायी न्यायको न्यायवर्धनः अनित्यो नियतो नित्यो न्यायमूर्ते नमोऽस्तु ते। त्वं देवत्रायशे प्राप्तान् पालयस्यर्पवस्थितान् उद्धृत्राणादितान् लोकान् लोकचक्षुर्नमोऽस्तु ते। दमनोऽसि त्वं दुर्दान्तः सध्यानां चैव साधकः बन्धुः स्वबन्धुहीनानां नमस्ते बन्धुरूपिणे। त्वं देवर्षिकर्ता च प्रकृतिः पुरुषः प्रभुः छाया संज्ञा प्रतिष्ठापि निरालम्बो निराश्रयः आश्रयः सर्वभूतानां नमस्तेस्तु सदा मम। त्वं देव सर्वतश्चक्षुः सर्वतः सर्वदा गतिः सर्वदः सर्वदा सर्वः सर्वसेव्यस्त्वमार्तिः। त्वं देव ध्यानिनां ध्यानं योगिनां योग उत्तमः। त्वं भासा फलदः सर्वः सद्यः पापहरो विभुः सर्वातिनाशमनो नासि करणं करुणा विभुः। दया शक्तिः क्षमावाशः सघृणघृणमूर्तिमान् त्वं देव सृष्टिसंहार स्थितिरूपः सुराधिपः। बकः शोषो वको दाहस्तुषारो दहनात्मकः प्रणयतार्तिर्हरो योगी योगमूर्ते नमोऽस्तु ते। त्वं देव हृदयानन्द शिरो रत्नप्रभामणिः बोधकः पाठकोऽध्यायी घ्राणो घ्राणात्मकः। त्वं देव नियमो न्यायी न्यायको न्यायवर्धनः अनित्यो नियतो नित्यो न्यायमूर्ते नमोऽस्तु ते। त्वं देवत्रायशे प्राप्तान् पालयस्यर्पवस्थितान् उद्धृत्राणादितान् लोकान् लोकचक्षुर्नमोऽस्तु ते। दमनोऽसि त्वं दुर्दान्तः सध्यानां चैव साधकः बन्धुः स्वबन्धुहीनानां नमस्ते बन्धुरूपिणे। त्वं देवर्षिकर्ता च प्रकृतिः पुरुषः प्रभुः छाया संज्ञा प्रतिष्ठापि निरालम्बो निराश्रयः आश्रयः सर्वभूतानां नमस्तेस्तु सदा मम। त्वं देव सर्वतश्चक्षुः सर्वतः सर्वदा गतिः सर्वदः सर्वदा सर्वः सर्वसेव्यस्त्वमार्तिः। त्वं देव ध्यानिनां ध्यानं योगिनां योग उत्तमः। त्वं भासा फलदः सर्वः सद्यः पापहरो विभुः सर्वातिनाशमनो नासि करणं करुणा विभुः। दया शक्तिः क्षमावाशः सघृणघृणमूर्तिमान् त्वं देव सृष्टिसंहार स्थितिरूपः सुराधिपः। बकः शोषो वको दाहस्तुषारो दहनात्मकः प्रणयतार्तिर्हरो योगी योगमूर्ते नमोऽस्तु ते। त्वं देव हृदयानन्द। शिरोरत्नप्रभामणिः। बोधकः पाठकोऽध्यायी घ्राणो घ्राणात्मकः। त्वं देव नियमो न्यायी न्यायको न्यायवर्धनः। अनित्यो नियतो नित्यो न्यायमूर्ते नमोऽस्तु ते। त्वं देव त्रायसे प्राप्तान् पालयस्यर्पवस्थितान्। उद्धत्राणादितान् लोकान् लोकचक्षुर्नमोऽस्तु ते। दमनोऽसि त्वं दुर्दान्तः सध्यानां चैव साधकः। बन्धुः स्वबन्धुहीनानां नमस्ते बन्धुरूपिणे। त्वं देव ऋषिकर्ता च प्रकृतिः पुरुषः प्रभुः। छाया संज्ञा प्रतिष्ठापि निरालम्बो निराश्रयः। आश्रयः सर्वभूतानां नमस्तेस्तु सदा मम। त्वं देव सर्वतश्चक्षुः सर्वतः सर्वदा गतिः। सर्वदः सर्वदा सर्वः सर्वसेव्यस्त्वमार्तिः। त्वं देव ध्यानिनां ध्यानं योगिनां योग उत्तमः। त्वं भासा फलदः सर्वः सद्यः पापहरो विभुः। सर्वातिनाशमनो नासि करणं करुणा विभुः। दया शक्तिः क्षमावाशः सघृणघृणमूर्तिमान्। त्वं देव सृष्टिसंहार स्थितिरूपः सुराधिपः। बकः शोषो वको दाहस्तुषारो दहनात्मकः। प्रणयतार्तिर्हरो योगी योगमूर्ते नमोऽस्तु ते। त्वं देव हृदयानन्द शिरोरत्नप्रभामणिः। बोधकः पाठकोऽध्यायी घ्राणो घ्राणात्मकः। त्वं देव नियमो न्यायी न्यायको न्यायवर्धनः। अनित्यो नियतो नित्यो न्यायमूर्ते नमोऽस्तु ते। त्वं देव त्रायसे प्राप्तान् पालयस्यर्पवस्थितान्। उद्धत्राणादितान् लोकान् लोकचक्षुर्नमोऽस्तु ते। दमनोऽसि त्वं दुर्दान्तः सध्यानां चैव साधकः। बन्धुः स्वबन्धुहीनानां नमस्ते बन्धुरूपिणे। त्वं देव ऋषिकर्ता च प्रकृतिः पुरुषः प्रभुः। छाया संज्ञा प्रतिष्ठापि निरालम्बो निराश्रयः। आश्रयः सर्वभूतानां नमस्तेस्तु सदा मम। त्वं देव सर्वतश्चक्षुः सर्वतः सर्वदा गतिः। सर्वदः सर्वदा सर्वः सर्वसेव्यस्त्वमार्तिः। त्वं देव ध्यानिनां ध्यानं योगिनां योग उत्तमः। त्वं भासा फलदः सर्वः सद्यः पापहरो विभुः। सर्वातिनाशमनो नासि करणं करुणा विभुः। दया शक्तिः क्षमावाशः सघृणघृणमूर्तिमान्। त्वं देव सृष्टिसंहार स्थितिरूपः सुराधिपः। बकः शोषो वको दाहस्तुषारो दहनात्मकः। प्रणयतार्तिर्हरो योगी योगमूर्ते नमोऽस्तु ते। त्वं देव हृदयानन्द शिरोरत्नप्रभामणिः। बोधकः पाठकोऽध्यायी घ्राणो घ्राणात्मकः। त्वं देव नियमो न्यायी न्यायको न्यायवर्धनः। अनित्यो नियतो नित्यो न्यायमूर्ते नमोऽस्तु ते। त्वं देव त्रायसे प्राप्तान् पालयस्यर्पवस्थितान्। उद्धत्राणादितान् लोकान् लोकचक्षुर्नमोऽस्तु ते। दमनोऽसि त्वं दुर्दान्तः सध्यानां चैव साधकः। बन्धुः स्वबन्धुहीनानां नमस्ते बन्धुरूपिणे। इति श्री रविस्तोत्रं सम्पूर्णम्।